श्रीकृष्णाय परब्रह्मणे नमः। दशकं 47 उलूखलबन्धनवर्णनम्। एकदा दधिविमातकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्य पपिवान् पयोधरौ। अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते। सामिपीतरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्त देव दधिभाजनं त्वया। उच्चलध्वनितमुच्चकैस्तथा सन्निशम्य जननी समादृता त्वद्यशो विसरवद्ददर्श सा सद्य एव दधि विस्तृतं क्षितौ। वेदमार्गपरिमार्गितं रुषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतिन्युलूखले दीयमाननवनीतमोतवे। त्वां प्रगृह्य बत भीतिभावना भासुराननसरोजमाशु सा रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे। बन्धुमिच्छति यमेव सज्जनस्तं भवन्तमयि बन्धुमिच्छति सा नियुज्य रशना गुणान् बहून् द्व्यङ्गुलोनमखिलं किलैक्षत। विस्मितोत्स्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यतां नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यताः। स्थीयतां चिरमुलूखले कलेत्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः। यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात्। श्रीकृष्णाय परब्रह्मणे नमः।